वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्री गणेशाय नमः श्री गणेशाय नमः श्री गुरुभ्यो नमः श्री गुरुभ्यो नमः श्री हनुमते नमः श्री हनुमते नमः श्री सीतारामाभ्यां नमः श्री सीतारामाभ्यां नमः शुक्लाम्बरधरं विष्णुं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये सर्वविघ्नोपशान्तये अखण्डमण्डलाकारम् अखण्डमण्डलाकारम् व्याप्तं येन चराचरम् व्याप्तं येन चराचरम् तत्पदं दर्शितं येन तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः सरस्वती नमस्तुभ्यं सरस्वती नमस्तुभ्यं वरदे कामरूपिणी वरदे कामरूपिणी विद्यारम्भं करिष्यामि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सिद्धिर्भवतु मे सदा रामाय रामभद्राय रामाय रामभद्राय रामचन्द्राय वेधसे रामचन्द्राय वेधसे रघुनाथाय नाथाय रघुनाथाय नाथाय सीतायाः पतये नमः सीतायाः पतये नमः अञ्जनानन्दनं वीरम् अञ्जनानन्दनं वीरम् जानकीशोकनाशनम् जानकीशोकनाशनम् कपीशमक्षहन्तारम् कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् वन्दे लङ्काभयङ्करम् कूजन्तं राम रामेति कूजन्तं राम रामेति मधुरं मधुराक्षरम् मधुरं मधुराक्षरम् आरुह्य कविताशाखाम् आरुह्य कविताशाखाम् वन्दे वाल्मीकिकोकिलम् वन्दे वाल्मीकिकोकिलम् श्रीराम जय राम जय जय राम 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 श्री हनुमान जय हनुमान जय जय हनुमान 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 तपस्वाध्याय निरतम् तपस्वाध्याय निरतम् तपस्वी वाग्विदाम्बरम् तपस्वी वाग्विदाम्बरम् नारदं परिपप्रच्छ नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् वाल्मीकिर्मुनिपुङ्गवम् कौन्वस्मिन् साम्प्रतं लोके कौन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः चारित्रेण च को युक्तः सर्वभूतेषु को हितः सर्वभूतेषु को हितः विद्वान् कः कः समर्थश्च विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः कश्चैकप्रियदर्शनः आत्मवाङ्कोजितक्रोधः आत्मवाङ्कोजितक्रोधः द्वितिमान्कोन्नसूयकः द्वितिमान्कोन्नसूयकः कस्य विभ्यति देवाश्च कस्य विभ्यति देवाश्च जातरोषस्य
संयुगे चातुर्रोषस्य संयुगे एतदिच्छाम्यहं श्रोतुम् एतदिच्छाम्यहं श्रोतुम् परं कौतूहलं हि मे महर्षेत्वं समर्थोऽसि ज्ञातुमेवंविधं नरम् श्रुत्वा चैतत्रिलोकज्ञः वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवः रामो नाम जनैश्रुतः नियतात्मा महावीर्यः द्युतिमान् धृतिमान् वशी बुद्धिमानीति मान्वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासः गूढजत्रुरिन्दमः आजानुबाहुः सुशिराः सुललाटस्सुविक्रमः समसमविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षः लक्ष्मीवाञ्छुबलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्विज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् प्रजापतिसमश्रीमान् धातारिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्रैव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धन्यवादः ऋषि वेदा च we completed what the 16 shlokas where they are describing Rama's characteristics right after this the story of Ramayana starts khalu dhanyawad you can sit down sit here and now we are going with Anish okay
शंकर है तो